अदृष्टकारकः रोगः। सुरपुरे शतक्रतुः नामकः कश्चित् वैद्यः आसीत्। सः द्वितीयधन्वन्तरिः इति प्रसिद्धः आसीत्। रोगः यः कोऽपि वा भवतु, तस्य उपशमने सः सिद्धहस्तः आसीत्। बहुकालपर्यन्तं सः अपुत्रः आसीत्। अनन्तरं तस्य दशक्रतुः नाम पुत्रः सञ्जातः। अतः सः मातापित्रोः लालनापात्रतां गतः आसीत्। प्रौढत्वं प्राप्तवान् सः यथा महाबुद्धिमान् जातः, तथैव अनुक्तग्राही अपि जातः। बाल्ये तस्य परिष्कारः न कृतः आसीत् इति कारणतः सः तारुण्ये मातापित्रोः वचनपरिपालकः न जातः। दशक्रतोः दुरभ्यासाः यद्यपि न आसन्, तथापि सः गुणशाली तु न आसीत्। यथा रोचते तथा कार्यं करोति स्म सः। बहुधा उक्तः चेत् अपि सः पितुः सकाशात् वैद्यविद्यां न अभ्यस्तवान्। अन्येषाम् उपहासः, कृतस्य दोषस्य अनङ्गीकारः, ज्येष्ठानां विषये अश्रद्धा इत्यादयः तस्य स्वभावाः आसन्। तं बहुधा उपदिश्य अपि किमपि फलम् अप्राप्तवान् तस्य पिता कदाचित् तम् उद्दिश्य, उत्तमजनानाम् आरोग्यमपि उत्तमं भवति। भवान् स्वपरिष्कारं यदि न करिष्यति तर्हि केनचित् अपरिहाररोगेण पीडितः भविष्यति इति बोधितवान्। दशक्रतुः पितुः वचनम् उपेक्षितवान्। ततः मासानन्तरं कदाचित् प्रातःकाले उत्थाय दशक्रतुः स्वशरीरं दृष्टवान्। आशरीरं रक्तश्वेतकालकानि दृश्यन्ते स्म। शतक्रतुः तस्य शरीरं दृष्ट्वा खिन्नः सन् किञ्चित् औषधं दत्तवान्। तेन औषधेन दशक्रतोः मुखे हस्तपादयोः च उत्पन्नानि कालकानि अदृश्यतां गतानि। परन्तु बहूनि दिनानि अतीतानि चेत् अपि उदरे पृष्ठे च स्थितानि कालकानि न अपगतानि। तानि यथा न दृश्येरन् तथा सर्वदा युतकं धृत्वा एव अटति स्म दशक्रतुः। विधेयतां विनयं च अभ्यस्य दुःखं त्यजतु। ज्येष्ठेषु गौरवं प्रदर्शयतु। कोपस्य निग्रहं करोतु। ततः भवान् रोगमुक्तः भविष्यति इति उक्तवान् शतक्रतुः। दशक्रतोः तस्मिन् वचने विश्वासः न उत्पन्नः। वस्तुतः पिता एव रोगागमनस्य कारणम्। मदीये आहारे किञ्चित् औषधं योजयित्वा दत्तवान् स्यात् सः इति चिन्तितवान् दशक्रतुः। एतं सन्देहं मातरम् उक्तवान् सः। सा पतिम् एतत् उक्तवती। तच्छ्रुत्वा खिन्नः शतक्रतुः, अहं मम शत्रोः रोगपरिहारार्थम् अपि उत्तमम् औषधम् एव दास्यामि। शत्रवे अपि रोगजनकम् औषधं कदापि न दास्यामि इति उक्तवान्। परन्तु दशक्रतोः मनसि तु पितुः विषये सन्देहः आसीत् एव। कानिचन दिनानि अतीतानि। कदाचित् शतक्रतोः समीपं कश्चित् रोगी आगतवान्। दशक्रतुः येन रोगेण पीडितः आसीत्, तेन एव रोगेण पीडितः आसीत् सः अपि। शतक्रतुः तस्मै औषधं दत्त्वा, ज्येष्ठेषु गौरवं भवतु, कनिष्ठेषु दया भवतु, कोपस्य दुःखस्य च निग्रहं करोतु, तेन अचिरात् एव भवान् रोगमुक्तः भविष्यति इति उक्तवान्। सप्ताहाभ्यन्तरे एव सः रोगी सम्पूर्णतया रोगमुक्तः जातः। एतत् अवलोकितवान् दशक्रतुः पितुः समीपम् आगत्य रूक्षस्वरेण उक्तवान्, सः रोगी सप्ताहाभ्यन्तरे एव रोगमुक्तः जातः। भवान् उद्देशपूर्वकं मह्यम् उत्तमम् औषधं न दत्तवान्। तस्मै यत् औषधं दत्तवान्
तत् एव मह्यमपि ददातु, अन्यथा मयि भवतः प्रीतिः नास्ति एव इति भावयामि इति उक्तवान्। तदा शतक्रतुः हसन्, यादृशम् औषधं तस्मै दत्तं तादृशम् एव दत्तम् अस्ति भवते अपि, तथापि सन्देहः भवन्तं बाधते। तस्य निवारणार्थम् एकः एव मार्गः, स्वयं वैद्यशास्त्रस्य अध्ययनम्। तथा कृतं चेत् भवान् सत्यं स्वयं ज्ञातुं शक्ष्यति इति उक्तवान्। वैद्यशास्त्रस्य अध्ययने मम आसक्तिः नास्ति। यस्य पठनात् मम रोगस्य चिकित्साक्रमः ज्ञातुं शक्यः तत् पुस्तकं मह्यं ददातु, तत् पठित्वा चिकित्साक्रमं ज्ञास्यामि इति उक्तवान् दशक्रतुः। वैद्यशास्त्रे मनुष्य शरीरतत्त्वविषये विवराणि सन्ति। अस्माकम् आहारविषये, विविधमूलानां विषये, तेषां गुणावगुणानां विषये च वर्णितम् अस्ति। एतत् सर्वं ज्ञात्वा वैद्येन चिकित्साक्रमः निर्णेतव्यः भवति। अमुकरोगस्य कृते अमुक औषधम् इति वैद्यशास्त्रे कुत्रापि उक्तं न भवति। वैद्यः अनुभवबलात् कस्मै किम् औषधं दातव्यम् इति निर्णयति। वैद्यः भवितुं वैद्यशास्त्रस्य अध्ययनम् अनिवार्यम् इति उक्तवान् शतक्रतुः। एतत् श्रुतवतः दशक्रतोः मनसि रोषः उत्पन्नः। पिता असमीचीनम् एव औषधं मह्यं दत्तवान् इत्येतत् प्रमाणीकरणीयम्। मदीयरोगस्य उपशमनं मया एव साधनीयम् इति निश्चितवान् सः। ततः आरभ्य सः स्वयम् एव वैद्यकीयग्रन्थान् पठितुम् उद्युक्तः अभवत्। एतत् ज्ञातवान् शतक्रतुः तम् उद्दिश्य, वत्स, स्वयं पठित्वा ज्ञातुम् अधिककालः आवश्यकः। स्वाध्यायात् सर्वम् अवगन्तुं न शक्यते अपि। अतः एव प्राज्ञाः वदन्ति, सर्वविधाः अपि विद्याः गुरुमुखात् एव ज्ञातव्याः इति। पितुः ऋते श्रेष्ठः गुरुः नास्ति इति स्मरतु इति उक्तवान्। शीघ्रं वैद्यशास्त्रं ज्ञातव्यम् इति प्रबला इच्छा आसीत् खलु दशक्रतोः। अतः सः पितुः प्रस्तावं विना विरोधम् अङ्गीकृतवान्। स्वयं तु सः बुद्धिमान् आसीत् एव। शतक्रतुः समर्थः वैद्यः, उत्तमबोधकः च आसीत्। अतः वर्षाभ्यन्तरे एव दशक्रतुः वैद्यशास्त्रस्य सर्वान् सूक्ष्मान् विषयान् ज्ञातवान्। स्वरोगार्थं योग्यम् औषधम् अपि ज्ञातवान् दशक्रतुः। तस्य सज्जीकरणार्थं मूलद्वयस्य आवश्यकता आसीत्। तादृशानि मूलानि मम गृहे न सन्ति, समीपवनात् तानि आनेतव्यानि इति उक्तवान् शतक्रतुः। स्वरोगस्य निवारणं स्वयं करणीयम् इति चिन्तयन् दशक्रतुः समीपस्थं वनं गतवान्। बहुधा अटनानन्तरम् एकत्र आवश्यकमूलानि तेन दृष्टानि। यावत् तानि छेत्तुं सः उद्युक्तः, तावता कश्चित् बाणः आगत्य तस्य पार्श्वे पतितः। बाणस्य अल्पस्पर्शात् तस्य दक्षिणहस्तस्थं चर्म किञ्चित् अपगतम् आसीत्। विशेषः व्रणः तु न जातः। दशक्रतुः कोपेन, कः सः दुष्टः मदान्धः नराधमः मां लक्ष्यीकृत्य बाणं क्षिप्तवान् इति स्वगतम् उच्चस्वरेण उक्त्वा झटिति पृष्ठतः दृष्टवान्। तदा तेन तत्र देशस्य राजा दृष्टः। राजा मृगयार्थम् आगतः आसीत्। कञ्चित् पशुं लक्ष्यीकृत्य प्रयुक्तः बाणः अकस्मात् एतस्य समीपम् आगतः आसीत्। राजा दशक्रतुं पश्यन् हसन् उक्तवान्, अहम् उद्देशपूर्वकं भवन्तं लक्ष्यीकृत्य बाणं न प्रयुक्तवान्। भवान् अपि उद्देशपूर्वकं मां न निन्दितवान्। मम दोषम् अहम् अङ्गीकरोमि। अज्ञात्वा एतस्य देशस्य राजानं भवान् निन्दितवान्। तं दोषं भवान् अपि अङ्गीकरोतु, तदा सर्वं सम्यक् भविष्यति इति उक्तवान्। परन्तु दशक्रतुः
बाणप्रयोगः दोषाय, अतः भवान् अङ्गीकृतवान्। बाणेन अहं स्पृष्टः इति कारणतः अहं भवन्तं निन्दितवान्। तत्र मम दोषः कोऽपि नास्ति इति रूक्षतया उक्तवान्। अहम् एतस्य देशस्य राजा, प्रथमं गौरववादनम् अभ्यस्यस्तु भवान् इति उक्तवान् राजा। तथापि दशक्रतुः शान्तः न जातः। यदि सामान्येन दोषः क्रियते तर्हि तस्य एकस्य क्लेशः भविष्यति। राजा दोषं करोति चेत् देशस्य एव क्लेशः भविष्यति। यः राजा दोषं करोति सः गौरवार्हः न। अहं मम दोषं न अङ्गीकरोमि इति रूक्षस्वरेण एव उक्तवान् सः। तेन राजा कुपितः। सः द्वित्रवारं करताडनं कृतवान्। तच्छ्रुत्वा दशभटाः तत्र उपस्थिताः अभवन्। राजा तान् उद्दिश्य, यः दोषम् अङ्गीकृतवान् तम् अपि एषः निन्दति। राजा गौरवेण द्रष्टव्यः इत्यपि एषः न जानाति। अतः शतकशाताडनैः एषः दण्ड्यताम् इति उक्तवान्। तावता एव भटाः दशक्रतुम् आकृष्य गृहीतवन्तः। कश्चित् भटः कषां गृहीतवान्। परिस्थितेः गम्भीरतां ज्ञातवतः दशक्रतोः मनसि महद्भयम् उत्पन्नम्। सः कम्पमानः सन्, महाप्रभो, अहं प्रसिद्धस्य वैद्यस्य शतक्रतोः पुत्रः अनारोग्येण पीडितः सन् कष्टेन मूलान्वेषणं कुर्वन् अत्र आगतवान् अस्मि। अनारोग्यस्य कारणेन एव दुःखं कोपः च मम अधिकः जातः। अतः एव अयोग्यवचनानि उक्तवान् अस्मि। कृपया अहं क्षन्तव्यः इति उक्तवान्। राजा अनङ्गीकारपूर्वकं शिरः चालयन्, कषां दृष्ट्वा एव भवति परिवर्तनं जातम्। यदि ताडनं प्राप्स्यते तर्हि तत् परिवर्तनं चिरकालं स्थास्यति। अतः ताडनं प्राप्नोतु इति उक्तवान्। कश्चन भटः ताडयितुं दशक्रतोः युतकं निष्कासितवान्। तस्य शरीरं दृष्ट्वा राजा, तस्य भटाः च दिग्भ्रान्ताः जाताः। तस्य शरीरं विविधवर्णकालकैः युक्तं सत् जुगुप्साजनकम् आसीत्। एषः रोगपीडितः इति तु सत्यम् एव, अतः त्यजन्तु एतम् इति भटान् उक्तवान् राजा। अहो रक्षितः अहम् इति स्वागतं वदन् वस्त्राणि धृत्वा मूलानि स्वीकृत्य गृहम् आगत्य दशक्रतुः पितरं प्रवृत्तं सर्वम् उक्त्वा, यद्यपि भवता पूर्वं बहुधा बोधितम् आसीत् तथापि अहं न ज्ञातवान् आसं यत् वचनस्य अनियन्त्रणम् आपत्करम् इति। अद्य अहं स्वानुभवात् तद् ज्ञातवान्। अन्यच्च यदि अहं चर्मरोगेण पीडितः न स्यां तर्हि अद्य चूर्णीकृतः अभविष्यम् इति उक्तवान्। एतस्य रोगस्य कारणात् एव भवान् वैद्यशास्त्रम् अभ्यस्तवान्। रोगकारणात् एव भवान् कषाताडनात् मुक्तिम् अपि प्राप्तवान्। कोपः जिह्वायाः अनियन्त्रणं च आपत्करम् इत्यपि भवान् अवगतवान् अस्ति। अतः रोगः उपकारकः एव जातः भवद्विषये इति उक्त्वा शतक्रतुः पुत्राय योग्यम् औषधं दत्त्वा तं रोगमुक्तं कृतवान् अचिरात् एव। कथा समाप्ता।